ॐ स्वामिनारायणाय नमः। साक्षादक्षरपुरुषोत्तमाय नमः। परमात्मने नमः। परब्रह्मणे नमः। भगवते नमः। पुरुषोत्तमाय नमः। अक्षरधामवासाय नमः। दिव्यसुन्दरविग्रहाय नमः। साकाराय नमः। द्विभुजाय नमः। अनादये नमः। साकाराक्षरसेविताय नमः। दिव्यासनोपविष्टाय नमः। अनन्तमुक्तपूजिताय नमः। सर्वकरणशक्ताय नमः। समर्थाय नमः। भक्तिनन्दनाय नमः। दिव्यजन्मने नमः। महाराजाय नमः। दिव्यकर्मणे नमः। महामतये नमः। नारायणाय नमः। घनश्यामाय नमः। नीलकण्ठाय नमः। तपःप्रियाय नमः। अनासक्ताय नमः। तपस्विने नमः। अलिप्ताय नमः। भक्तवत्सलाय नमः। नैकमोक्षार्थयात्राय नमः। सर्वात्मने नमः। दिव्यताप्रदाय नमः। स्वेच्छाधृतावताराय नमः। सर्वावतारकारणाय नमः। ईश्वरेशाय नमः। स्वयं सिद्धाय नमः। भक्तसङ्कल्पपूरकाय नमः। सन्तीर्णसरयूवारये नमः। हिमगिरिवनप्रियाय नमः। पुल्हाश्रमवासिने नमः। पवित्रीकृतमानसाय नमः। साक्षराय नमः। सहजानन्दाय नमः। सर्वानन्दप्रदाय नमः। प्रभवे नमः। प्रणीतदिव्यसत्सङ्गाय नमः। हरिकृष्णाय नमः। सुखाश्रयाय नमः। सर्वज्ञाय नमः। सर्वकर्त्रे नमः। सर्वभर्त्रे नमः। नियामकाय नमः। सदा सर्वसमुत्कृष्टाय नमः। शाश्वतशान्तिदायकाय नमः। धर्मसुताय नमः। सदाचारिणे नमः। सदाचारप्रवर्तकाय नमः। सधर्मभक्तिसङ्गोप्त्रे नमः। दुराचारविदारकाय नमः। दयालवे नमः। कोमलात्मने नमः। परदुःखासहाय नमः। मृदवे नमः। सन्त्यक्तसर्वथा हिंसाय नमः। हिंसावर्जितयागकृते नमः। सकलवेदवेद्याय नमः। वेदसत्यार्थबोधकाय नमः। वेदज्ञाय नमः। वेदसाराय नमः। वैदिकधर्मरक्षकाय नमः। दिव्यचेष्टाचरित्राय नमः। सर्वकारणकारणाय नमः। अन्तर्यामिणे नमः। सदा दिव्याय नमः। ब्रह्माधीशाय नमः। परात्पराय नमः। दर्शिताक्षरभेदाय नमः। जीवेशभेददर्शकाय नमः। मायानियामकाय नमः। पञ्चतत्त्वप्रकाशकाय नमः। सर्वकल्याणकारिणे नमः। सर्वकर्मफलप्रदाय नमः। सकलचेतनोपास्याय नमः। शुद्धोपासनबोधकाय नमः। अक्षराधिपतये नमः। शुद्धाय नमः। शुद्धभक्तिप्रवर्तकाय नमः। स्वामिनारायणेत्याख्यदिव्यमन्त्रप्रदायकाय नमः। स्वप्रतिमाप्रतिष्ठाकृते नमः। स्वसम्प्रदायकारकाय नमः। प्रस्थापितस्वसिद्धान्ताय नमः। ब्रह्मज्ञानप्रकाशकाय नमः। गुणातीतोक्तमाहात्म्याय नमः। अक्षरात्मैक्यप्रबोधकाय नमः। मूलाक्षरगुणातीतस्वरूपपरिचायकाय नमः। भक्तिलभ्याय नमः। कृपासाध्याय नमः। भक्तदोषनिवारकाय नमः। शास्त्रीस्थापितस्सब्रह्मधातुमूर्तये नमः। अलौकिकाय नमः। ब्रह्मद्वारकप्राकट्याय नमः। सम्यगक्षरसंस्थिताय नमः। समाधिकारकाय नमः। निखिलपापनाशकाय नमः। सर्वतन्त्रस्वतन्त्राय नमः। मायिकगुणवर्जिताय नमः। दिव्यानन्तगुणाय नमः। अनन्तनाम्ने नमः। अक्षरपुरुषोत्तममहाराजाय नमः। गुणातीतानन्दस्वामिमहाराजाय नमः। भगतजी महाराजाय नमः। शास्त्रीजी महाराजाय नमः। योगीजी महाराजाय नमः। प्रमुखस्वामी महाराजाय नमः। महन्तस्वामी महाराजाय नमो नमः। ॐ।